प्रभातं मित्राणि नमः संस्कृताय स्वागतम् अस्ति भवतां भवतीनां च सुधर्मां श्रोतुं सम्प्रति सुधर्मां श्रूयन्ताम्। श्री नरेंद्र मोदिना दक्षिण भारत प्रवासः मैसूरु सहस्राधिक जनानां भारतीय जनता पक्षस्य निर्वाचन समावेशे पूर्वप्रधानिना देवे गौडेन साकं प्रधानी नरेंद्र मोदी भागम् अवहत्। मंगलूरुनगरे बृहत्यां पथ शोभायात्रायां मार्ग पार्श्वयोः श्रीमोदीं द्रष्टुं सहस्राधिका जनाः अवर्तन्त। भारतीय जनता पक्षस्य लोकसभाभ्यर्थिनौ कोट श्रीनिवास पूजारी नवीन चौटा च मोदिना सह अलंकृत वाहने आस्तां श्रोतारः अग्रेसरामः। भारतवर्षे दृढं प्रशासनं भवेत्। नवदेहली। भारतवर्षस्य प्रजाभिः भारतीय जनता पक्षस्य प्रजाभिः भारतीय जनता पक्षस्य अभ्यर्थिभ्यो मतानि देयानि। प्रपंचे बहुत्र अशान्तिर्वर्तते। शान्तिं सुस्थिरां कर्तुं भारतदेशे सुस्थिरः सर्वकारो भवेत् इति प्रधानमन्त्री श्री नरेंद्र मोदी अवदत्। भारतीय जनता पक्षस्य संकल्प पत्रं जनार्पितं कृत्वा स भाषते स्म। युद्धादि आपत्सु देशान्तरे स्थितानां भारतीयानां सुरक्षायै भारतीय जनता पक्ष आद्यतां ददाति इति च प्रधानमन्त्री अवोचत्। दशभ्यो वर्षेभ्यः प्राक् भारतदेशः पञ्चसु दुर्बलदेशेषु एक इति वदन्ति स्म। इदानीं तु पंचसु प्रबलदेशेषु भारतम् एकम् इति परिगणयन्ति इति च श्री नरेंद्र मोदी अवदत्। संकल्प पत्रे एको देशः एकं निर्वाचनम् एक रूप नागरिक संहितायाः समानयनं च प्रमुखरूपेण निर्दिष्ट लक्ष्ययुतं वर्तते। मुंबई अहमदाबाद नगरयोः बुलेट रेल मार्ग निर्माणम् अंतिम स्तरे वर्तते। एतेन सहैव पूर्वोत्तर दक्षिणेषु प्रत्येकं 3 बुलेट मार्गान् कृत्वा बुलेट रेल यानानि आरप्स्यन्ते। 37 तमे भारते ओलिम्पिक्स क्रीडाकूटस्य आयोजनाय प्रयत्नः रैल संबंधे सेवार्थं सुपर आप नूतन रीत्या रैल यानानि वंदे भारतम शयनयानं निःशुल्कं धान्य वितरण प्रधानी आवास योजनायाः विस्तरणम् इत्यादयो अंशाः संकल्प पत्रे वर्तन्ते। प्रधानी मोदी एप्रिल 20 दिनांके कर्नाटकस्य बेंगलुरु चिक्कमंगलुरु भागे भारतीय जनता पक्षस्य समावेशे भागी भविष्यति। मणिपुरे शस्त्रास्त्राणां क्षेपण पेटिका इम्फाल चूरचंदपुरम जनांग हिंसाचारेण संत्रस्ते मणिपुरस्य राजधानी इम्फाल समीपे चूरचंद्रपुरे गमन मार्गे युष्माभिः आकृष्टानि शस्त्रास्त्राणि अत्र स्थापयन्तु इति लिखिता क्षेपण पेटिका स्थापिता अस्ति। संघर्षैः युक्ते प्रदेशेऽस्मिन् क्षेपण पेटिकाः तत्र तत्र दृश्यन्ते। जनाः हिंसाचारं त्यक्त्वा शान्तियुतं निर्वाचनं कर्तुम् एषु उपक्रमः। सूर्य किरण प्रयोगः यशस्वी। अयोध्या श्री बालराम मंदिरे एप्रिल 17 दिनांके श्रीरामनवमी श्रीराम जयंती संदर्भे बालरामस्य विग्रहोपरि सूर्य किरण स्पर्श प्रयोगः यशस्वी संजातः। रूरकेला केंद्रीय भवन संशोधन संस्थायाः तज्ज्ञानं सम्मुखे परीक्षा यशस्विनी इति श्रीराम जन्मभूमि तीर्थ क्षेत्र न्यासो सूचयत्। बेंगलुरु नगरस्य इंडियन इंस्टीट्यूट ऑफ एस्ट्रोफिजिक्स तज्ञाः एतस्य तंत्रज्ञानस्य निर्माणे प्रमुख पात्रम् अवहन्। रामनवमी दिने मध्याह्ने दर्पण त्रयस्य
साहाय्येन सार्धनिमेषद्वयं सूर्यरश्मयः बालरामस्य ललाटस्पर्शनं करिष्यन्ति। बाह्याकाश प्रवासाय भारतीयः वाशिंगटन अमेरिका सद्यः कालीनवर्षेषु बाह्याकाशप्रवासः प्रसिद्धिं प्राप्नुवन् अस्ति। इदं प्रथमतया भारतीयः प्रवासाय सिद्धो वर्तते। अमेजॉन संस्थायाः संस्थापकेन जेफ बेजोसेन आरब्धायां ब्लू ओरिजिन NS 17 प्रवासोद्यम योजनायाम् आन्ध्रप्रदेशस्य विजयवाटिका मूलीयः विमानचालकः उद्यमी च गोपी तोटपुरः बाह्याङ्गणं प्रवेष्टुं निरीक्षणे अस्ति। प्रवासदिनाङ्कः इतोपि न निश्चितः। गोपी तोटपुरः बाह्याकाशप्रवासं गन्तृषु आद्यमिति कीर्तिं भजते। परमेशः भारतमूलीयः पश्चिमः बाह्याकाशप्रवेशकः। एषः भारतमूलीयः पञ्चमः बाह्याकाशप्रवेशकः। एतावत् पूर्वं भारतीय वायुदलस्य विंग कमांडर राकेश शर्मा 84 अधिक 90 वर्षे कल्पना चावला सुनीता विलियम्स राजा चारी शिरीष मंडलश्च बाह्याकाशं गतवन्तो अवर्तन्त। आक्रमणाय क्षणगणना टेहरान टेल आविव अविव इस्रेल हमास उग्राणां मध्ये 7 मासेभ्यः संघर्षः प्रचलन् वर्तते। इदानीम् एषः प्रसङ्गः इरान इस्रेल देशयोः मध्ये संघर्षस्य सन्निवेशम् अजनयत्। यस्मिन्नपि क्षणे इस्रेल उपरि आक्रमणं कर्तुम् इरान सिद्धो अस्ति इति अमेरिका जागरां प्रादात्। गाजा पट्टी मध्ये विद्यमानानां हमास प्रशासनस्य परतया इरान स्थितो वर्तते इति अतः इस्रेल तदा तदा इरान उपरि अपि आक्रमणं कुर्वन् वर्तते। केभ्यश्चन दिनेभ्यः पूर्वं सीरियायां विद्यमानस्य इरान दूतावासस्य उपरि इस्रेल देशो आक्रम्य 2 इरानियन जनरल अमारयत्। तेभ्यश्चन दिनेभ्यः पूर्वं हमास उग्राणां मित्रदेश भूतस्य सीरिया राजधान्यां हमास उपरि इस्रेल क्षिपण्याक्रमणम् अकरोत्। तदा जनरल द्वयेन सह 5 जनाः मृताः। तन्नेपथ्ये इरान प्रतिकारस्य जागरां प्रादात्। तदनुसारम् इदानीम् इरान इस्रेल उपरि आक्रमणं कर्तुं सिद्धो वर्तते। श्रोतारः अग्रे सरामः। प्रसादाय 1,11,000 रूप्यकाणि केजी 100 किलो परिमितानि लड्डुकानि मिर्जापुरम् अयोध्यायां बालरामस्य नूतन मन्दिरे इदं प्रथमतया आचरिष्यमाणाय श्रीरामनवमी उत्सवाय नैवेद्य प्रसाद रूपेण वितरणं कर्तुम् 11,11,000 किलोग्राम लड्डुकानि अयोध्यां प्रति सम्प्रेषितानि। एतद्विषये मिर्जापुरस्य हंसबाला न्यासधारी अतुल कुमारः सक्सेनाकाशी विश्वनाथ तिरुपति बालाजी मंदिराभ्यां सह प्रति सप्ताहम् अन्यान्य देवालयेभ्यः लड्डुकानि प्रेषयिष्यन्ते। तथैव इदानीम् अयोध्यायां प्रति लड्डुकानि प्रेषितानि। अयोध्यायां बालरामस्य प्रतिष्ठा दिनेपि हंसबाबा आश्रमेण 40 केजी लड्डुकानि प्रेषितानि आसन् इति असूचयत्। जननियन्त्रणाय चर्चा अयोध्या क्षेत्रे जनसम्मर्दस्य नियन्त्रणं कर्तुं पंक्तिः जलघटकं प्रवेश निर्गमन मार्गाणां विषये श्रीराम जन्मभूमि तीर्थ क्षेत्र न्यासाय तिरुपति देवस्व अभियंत्रिगणं सूचनाः प्रादात्। तीर्थ क्षेत्र न्यासस्य आह्वानानुसारं गणः अयोध्यायाः सन्दर्शनम् अकरोत्। राम मंदिरे जनसम्मर्दः सरणिः जलघटक प्रवेश निर्गमन द्वार विषये
इतिवृत्तं समर्प्य चर्चा कृता आसीत्। इदानीं टीटीडी अभियन्त्रीगणः समस्या निवारणाय कांश्चन उपायान् असूचयत्। सियाचिन् सैन्यस्य 40 वर्षाणि। नवदेहली विश्वस्य अत्युन्नतायां समरभूमौ सियाचिन् जलशिलायाम् अस्माकं भारतराष्ट्रस्य सेना नियुक्तिं कृत्वा 4 दशकानि जातानि। कारकोरम पर्वतश्रेण्यां विद्यमानोऽयं प्रदेशः जगतो अत्युन्नतः सेनावलय इति अभिधानं प्राप्नोत्। समुद्रस्तरात् 20,000 पादोन्नते सियाचिन् जलशिला प्रदेशे 74 वर्षस्य एप्रिल 13 दिनाङ्के ऑपरेशन मेघदूत इति योजनायां सैन्यं स्थापितम्। ईरानेस्रालयोः युद्धं जेरुसेलम बद्धवैरिणोः ईरान इस्रेल देशयोः युद्धं सन्निहितम् इति भाति। इस्रेल देशस्य रक्षणाय वयं बद्धकङ्कणाः इति अमेरिका देशस्य राष्ट्रपतिः जो बाइडेनः उक्तवान्। अतः द्वयोः देशयोः युद्धं विशालतरं भविष्यति इति भीति सर्वत्र प्रसृता। समग्रे जगति इन्धनतैलस्य मूल्यं वर्धिष्यते इति भाति। भारतदेशस्य विमानानां प्रयाणे व्यत्यासो जातः। संग्रामस्य कारणेन प्रपञ्चस्य नानादेशानां नायकाः युद्धस्य वीरतया शान्तिं प्रतिष्ठापनाय च प्रयत्नशीलाः सन्ति। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्। नमो नमः।